एष रेडियो नेपालः सम्प्रति समाचाराः श्रूयन्ताम् प्रवाचकः उपेन्द्र दाहालः। राष्ट्रपतिना रामचन्द्र पौडेलेन आर्थिक कार्यविधिना वित्तीयोत्तरदायित्वेन च सह सम्बद्धः एतद्विक्रमवर्षीयः प्रथम संशोधनाध्यादेशः क्रियान्वितोऽस्ति। नेपालस्य संविधानस्य 14+शततम्याः धारायाः प्रथमोपधारायाः अनुसारेण मन्त्रिपरिषदः परामर्शेन अध्यादेशोऽसौ ह्यः क्रियान्वितोऽस्तीति राष्ट्रपतेः कार्यालयेन ज्ञापितं वर्तते। संचार सूचना प्रविधि मन्त्री रेखा शर्मा संचार क्षेत्रस्य पुनः संरचनायां सहयोग प्रापणत्वेन सर्वकारेण संचाराधिनियमः संचार परिसराधिनियमश्च आनीयमानो स्तः इति सूचयति। मन्त्रालयस्य कार्यभार निर्वहणस्य वर्षावधेः पूरणस्य अवसरे ह्यः मन्त्रालये आयोजिते पत्रकार सम्मेलने मन्त्री शर्मा संचार माध्यमानां सबलीकरणं संचारकर्मिणां वृत्तिगत सुरक्षा समावेशीकरणं च मन्त्रालयेन प्राथमिकतायां स्थापितानि सन्तीति प्रावोचत्। मन्त्री शर्मा श्रमजीवी पत्रकाराणां पारिश्रमिकस्य पुनरावलोकन प्रक्रियायाः अग्रे वर्धापनेन सहैव सर्वकारीय संचार माध्यमानां सर्वकारस्य जनतायाश्च सेतोः रूपेण विकसनस्य उद्देश्येन विभिन्न मातृभाषाणां समाचाराणां प्रकाशनं प्रसारणं च विद्यमाने स्तः इति असूचयत्। मन्त्री शर्मा सामाजिक सञ्जालस्य दुरुपयोगाय निरुत्साहनस्य उद्देश्येन एतद्विक्रमवर्षीया सामाजिक सञ्जाल व्यवस्थापन निर्देशिका क्रियान्विता अस्ति। सामाजिक सञ्जाल व्यवस्थापन सम्बद्धस्य विधेयकस्य प्रारूपस्य निर्माणकार्यम् अन्तिमचरणे प्राप्तमस्तीति च अज्ञापयत्। मन्त्री शर्मा सुरक्षण मुद्रण सम्बद्धं विधेयकं दूरसञ्चार विधेयकं सार्वजनिक सेवा प्रसारण विधेयकं चेति कतिचित् महत्वपूर्णानि विधेयकानि संघीय संसदि विमर्शनस्य क्रमे सन्ति। चलचित्र क्षेत्र व्यवस्थापन विधेयकं सूचना प्रविधि सम्बद्धं विधेयकं च निर्माणस्य क्रमे स्तः इति अज्ञापयत्। तत्पूर्वं संचार सूचना प्रविधि मन्त्रालये आयोजिते पत्रकार सम्मेलने मन्त्री शर्मा गत बुधवासरस्य मन्त्रिपरिषदः उपवेशस्य निर्णयान् सार्वजनिक कुर्वाणा सर्वकारेण सुर्खेत जनपदस्य वीरेन्द्रनगरे पशुवधशालायाः स्थापनायै अनुमतिं प्रदातुं निर्णीतमस्तीति ज्ञापितवती। एवमेव उपवेशेन बर्दिवास चिकित्सा महाविद्यालयस्य पूर्वाधार निर्माण विकासायोजनायै वर्दिवास नगरपालिकायाः माई स्थान सामुदायिक वनक्षेत्रस्य 0.58 हेक्टर परिमितां भूमिं प्रयोगाय प्रदातुं तत्क्षेत्रे स्थितान् वृक्षान् विद्युत स्तम्भान् च अपसारयितुं च स्वीकृति प्रदानार्थं निर्णीतमिति च मन्त्री शर्मा अबोधयत्। एवमेव मन्त्रिपरिषदः उपवेशेन एतद्विक्रमवर्षीयां हरित हाइड्रोजन नीतिं स्वीकर्तुं खुरुकोट भूम्येकीकरणायोजनायै आसन्न 67 च रोपनी परिमितां भूमिं घारीगाउँ चौरजहारी नूतन नगर भूम्येकीकरणायोजनायै आसन्न 585 च रोपनी परिमितां भूमिं प्रदातुम् एतद्विक्रमवर्षीयाय रामराजा प्रसाद सिंह स्वास्थ्य विज्ञान प्रतिष्ठान पूर्वाधार विकास समिति संघटनादेशाय स्वीकृतिं प्रदातुं च निर्णीतम् अस्तीति सर्वकारस्य प्रवक्ता संचार सूचना प्रविधि मन्त्री च रेखा शर्मा अज्ञापयत्। शिक्षा स्वास्थ्य सूचना प्रविधि समित्या MDMS नाम्न्याः दूरभाष व्यवस्थापन प्रणाल्याः टेरामक्स नाम्न्याः दूरसञ्चार सेवायाः गुणस्तर प्रवर्धनस्य अवैधानिक गतिविधेश्च नियामक प्रणाल्याः एनसेल संस्थायाः अंशभागितायाः क्रय विक्रयणस्य च सम्बन्धे अधुनावधि विहितायाः प्रक्रियायाः नीतिगत निर्णयस्य च विषयं सर्वकाराद् अभियाचितुं निर्णीतमस्ति। ह्यस्तनोपवेशस्य पश्चात् समित्या एतत्सम्बन्धे संचार मन्त्रालयस्य अन्तर्गतया समित्या विद्यमानस्य अनुसन्धानस्य प्रपत्राणि न्यायालयस्य आदेशाश्च इत्यादि सामग्रीः सप्तानां दिनानाम् अभ्यन्तरे समितेः समक्षं प्रस्तोतुं याचनायै निर्णीतमस्ति। विमर्शने संचार सूचना प्रविधि मन्त्री रेखा शर्मा त्यागपत्रेण अन्येन केनापि वा वञ्चनेन भ्रष्टाचारात् कोऽपि उन्मुक्तिं लब्धुं न
शक्नोतीति भाषमाणा त्रुटेः करणस्य अवकाशः कस्मै अपि नास्तीति अभासत। मन्त्री शर्मा दूरसञ्चार प्राधिकरणं स्वतन्त्रः नियामक निकायो वर्तते इति क्रयण सम्बद्धं कार्यं क्रयण प्रक्रियायाः अधिनियमस्य च अन्तर्गतं स्थित्वा प्राधिकरणेन स्वयमेव विधीयते इति चर्चयन्ति सर्वकारेण क्रयणस्य नीतिगत निर्णयमात्रं विधीयते इत्यभासत। संचार सूचना प्रविधि मन्त्रालयस्य सचिवः रामकृष्ण सुवेदी एमडीएमएस टेरामक्ष प्रणाल्योः आवश्यकतायां सत्यामपि अनयोः क्रयण प्रक्रियायां समस्यायाः काठिन्यस्य च विद्यमानत्वाद् अधिकार दुरुपयोगानुसन्धानायोगस्य माध्यमेन अनुसन्धानं विधीयते इत्यगदत्। विमर्शने सांसदाः एमडीएमएस टेरामक्ष प्रणाल्योः एनसेल दूरसञ्चार संस्थायाः अंशभागितायाः क्रय विक्रयण प्रक्रियायाः च निष्पक्षम् अनुसन्धानं विधीयते, वैधानिक क्षेत्रे उत्पन्नाः समस्याः समयेव अपसारणीयाः, नियामक निकायेन क्रय विक्रय प्रक्रियायां सम्पृक्तेन न भाव्यं च इत्यत्र बलं प्रादुः। राष्ट्रिय सभायाः अन्तर्गतायाः राष्ट्रिय सम्बद्धता समन्वय समितेः उपवेशेन स्तरगत सर्वकार्येषु परस्परं समन्वयं वर्धयितुं निर्दिष्टं वर्तते। उपवेशे भौतिक पूर्वाधार यातायात मन्त्री प्रकाश ज्वाला मूलमार्गस्य पुष्पलाल लोकमार्गस्य रेलमार्गस्य मेट्रो रेल विकासायोजनायाः कर्णाली लोकमार्गस्य कोशी लोकमार्गस्य च प्रगति विवरणं समितौ सूचयन्। रेलमार्गं मेट्रो रेल विकासायोजनां राष्ट्रिय गौरवस्य आयोजनानां सूचितः अपसारयितुं परामृशत्। उपवेशे भौतिक पूर्वाधार यातायात मन्त्रालयस्य सचिवः केशव कुमार शर्मा वनाधिनियमं निकुञ्जाधिनियमं वातावरणाधिनियमं च विकास मैत्रिणः विधातुं संशोधनाय परामृष्टवन्तः। उपवेशे सांसदः विकास निर्माणस्य कार्येषु विलम्बनस्य निर्माणाधीन मार्गेषु असमानतायाश्च कारणेन दुर्घटनाः वर्धमानाः सन्ति, अनुबन्धनस्य दीर्घकालं यावत् कार्यसम्पादनस्य अभावस्य च विषयेषु मन्त्रालयस्य ध्यानम् आकृष्टवन्तः। श्रमवृत्ति सामाजिक सुरक्षा मन्त्री शरदसिंह भण्डारी भाषते स्वदेशी श्रमं सम्मान्य मौलिकोत्पादनस्य कार्याय प्राथमिकता प्रदातव्या। ह्यः काष्ठमण्डपे आयोजिते कार्यक्रमे श्रममन्त्री भण्डारी स्थानीयोत्पादनानि प्रवर्ध्य स्वदेशे एव वृत्त्युपार्जनानां सर्जनस्य पक्षे सर्वकारोऽस्तीति समस्पष्टयत्। श्रममन्त्री भण्डारी उद्यमशीलतां विकसय्य स्वदेशे एव वृत्त्युपार्जनस्य सर्जनस्य परिस्थितिं निर्मातुम् आवश्यक नीतिगत व्यवस्था विद्यमानास्तीति असूचयत्। त्रिभुवन विश्वविद्यालयस्य प्रमाणपत्राणि ग्रहीतुं सम्बद्धैः जनैः परीक्षा नियन्त्रण कार्यालयं गमनस्य अनिवार्यता समाप्ता वर्तते। परीक्षा नियन्त्रण कार्यालयेन अस्यैव माघमासस्य 15 दिवसात् सम्पूर्णानां शैक्षिक प्रमाणपत्राणां कार्याणि वैद्युत सञ्जाल माध्यमेन करिष्यन्ते। परीक्षा नियन्त्रण कार्यालयस्य सम्बद्ध क्षेत्रीय कार्यालयेषु प्रेष्यन्ते इत्यतश्च विद्यार्थिभिः बल्खुवर्ती परीक्षा नियन्त्रण कार्यालयं वर्तिनं परीक्षा नियन्त्रण कार्यालयं गमनस्य आवश्यकता नास्तीति परीक्षा नियन्त्रकः पुष्पराज जोशी अज्ञापयत्। अस्यैव माघमासस्य 15 दिवसात् विद्यार्थिनः लब्धाङ्कपत्रम् अस्थायि प्रमाणपत्रम् पुनर्योग सम्बद्धं कार्यं प्रमाणपत्राणां प्रतिलिपीनां प्राप्तेः संशोधनस्य च कार्याणि च वैद्युत सञ्जालस्य माध्यमेन विधीयन्ते इति परीक्षा नियन्त्रकः जोशी असूचयत्। इति समाचाराः।